પ્રાચીન ભારતીય સંસ્કૃતિનો વારસો નિત્ય અને અદ્ભુત છે. એમાં માનવ જીવનના તમામ રહસ્યો વણાયેલા છે. બંધન અને મોક્ષ, અર્થ, કામ, ધર્મ અને મોક્ષ પુરુષાર્થ, સૃષ્ટિનું સર્જન અને વિસર્જન તથા સૃષ્ટિના આરંભથી યુગો પર્યંતનો માનવ ઇતિહાસ, આમ એમાં માનવ જીવનના તમામ પાસા દર્શાવવામાં આવ્યા છે. સ્કંદ પુરાણના ઉત્તરખંડમાં ભગવાન શિવજી અને જગજનની માં પાર્વતી વચ્ચેનો સંવાદ આપ્યો છે. એમાં માતા પાર્વતીએ ભગવાન શિવજીને પ્રણામ કરી વિનિત ભાવે ગુરુ તત્વ, એનું મહત્ત્વ અને પરમ તત્વ શું છે તે જણાવવા નિવેદન કર્યું. એમના પ્રશ્નથી પ્રસન્ન થઈ ભગવાન શિવજીએ મનુષ્ય માટે કલ્યાણકારી અને ગૂઢ રહસ્યમય ગુરુ ગીતા સંભળાવી. ગુરુ ગીતામાં અદ્ભુત ગુરુ મહાત્મ્ય અને કોઈ પણ ધર્મ કે સંપ્રદાયના મનુષ્ય માટે ઉત્તમ માર્ગદર્શન છે. આવી ગુરુ ગીતાનો પાઠ પ્રત્યેક મનુષ્યે નિત્ય કરવો જોઈએ. લાઈફ મિશને યોગીવર્ય સ્વામી રાજર્ષિ મુનિની પ્રેરણાથી ગુરુ ગીતાની ઓડિયો સીડી તૈયાર કરાવી છે, જે પ્રથમ આ મહાન પ્રણેતાના પુનિત પાદ પદ્મોમાં સમર્પિત કરીને અમે જનતા જનાર્દન માટે પ્રસ્તુત કરતા અતિ પ્રસન્નતા અનુભવીએ છીએ. अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मनि समस्तजगदाधारमूर्तये ब्रह्मणे नमः. सूत महाप्राज्ञ निगमागमपारग गुरुस्वरूपमस्माकं ब्रूहि सर्वमलापहम्. यस्य श्रवणमात्रेण देहि दुःखाद्विमुच्यते येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे. यत्प्राप्य न पुनर्याति नरः संसारबन्धनं तथाविधं परं तत्त्वं वक्तव्यमधुना त्वया. गुह्यतमं सारं गुरुगीता विशेषतः त्वत्प्रसादाच्च श्रोतव्या तत्सर्वब्रूहि सूतना. इति सम्प्रार्थितः सूतो मुनिसङ्घैर्मुहुर्मुहुः कुतूहलेन महता प्रोवाच मधुरं वच. शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगघ्निं गीतां मातृस्वरूपिणीम्. पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्पमन्दिरेऽत्यन्तसुन्दरे. व्याघ्राजिने समासीनं शुकादिमुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणं क्वचित्. प्रणम्रवदना शश्वन्नमस्कुर्वन्तमादरात् दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छति. ॐ नमो देवदेवेश परात्पर जगद्गुरो त्वां नमस्कुर्वते भक्त्या सुरासुरनरः सदा. विधि विष्णु महेन्द्राद्यैर्वन्द्यः खलु सदा भवान्. नमस्करोषि कस्मै त्वं नमस्काराश्रय किल.
भगवन् सर्वधर्मज्ञ व्रतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमुत्तमम्। इति सम्प्रार्थितः शश्वन् महादेवो महेश्वरः आनन्दभरितः स्वान्ते पार्वतीमिदमब्रवीत्। न वक्तव्यमिदं देवी रहस्यातिरहस्यकं न कस्यापि पुरा प्रोक्तं त्वद्भक्त्यर्थं वदामि तत्। मम रूपासि देवी त्वमतस्तत्कथयामि ते लोकोपकारकः प्रश्नो न केनापि कृतः पुरा। यस्य देवे परा भक्तिर्यथा देवे तथा गुरो तस्यैते कथिता ह्यर्था प्रकाशन्ते महात्मनः। यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुः स्मृतः विकल्पं व्यस्तु कुर्वित स नरो गुरुतल्पगः। वेदशास्त्रपुराणानि चेतिहासादिकानि च मन्त्रयन्त्रविद्यादीनि मोहनोच्चाटनाधिकम्। शैवशाक्तागमादीनि ह्यन्ये च बहवो मता अपभ्रंशाः समस्तानां जीवानां भ्रान्तचेतसाम्। जपस्तपोव्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वं विज्ञाय सर्वं व्यर्थ भवेत् प्रिये। गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लाभार्थं प्रयत्नस्तु कर्तव्यस्य मनीषिभिः। गूढा विद्या जगन्माया देहश्चाज्ञा सम्भव विज्ञानं यत्प्रसादेन गुरुशब्देन कथ्यते। देहि ब्रह्म भवेद्यस्मात् त्वत्कृपार्थं वदामि तत्। सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात्। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजस गुरुपादोदकं सम्यक् संसारार्णवतारकम्। अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत्। स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं। स्वदेशिकस्यैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनम्। काशीक्षेत्रं निवासश्च जाह्नवीचरणोदकं गुरुर्विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चयः। गुरुसेवा गया प्रोक्ता देहस्यादक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्र दत्तमनस्ततम्। गुरुवक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः। गुरोर्ध्यानं सदा कुर्यात्
पुरुषं स्वैरिणी यथा स्वाश्रमं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुमेव समाश्रयेत् गुरुवक्त्रे स्थिता विद्या गुरुभक्त्या च लभ्यते त्रैलोके स्फुटवक्तारो देवर्षि पितृमानवा गुकारश्चान्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्मा गुरुरेव न संशयः गुकारश्चान्धकारस्तु ऋकारस्तन्निरोधकृत् अन्धकारविनाशत्वात् गुरुरित्यभिधीयते गुकारश्च गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारोऽस्ति परं ब्रह्म मायाभ्रान्तिविमोचकम् सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेत् गुरुम् यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं सः एव सर्वसम्पत्तिः तस्मात् सम्पूजयेत् गुरुम् संसारवृक्षमारूढा पतन्ति नरकार्णवे यस्तान्नुद्धरते सर्वान् तस्मै श्रीगुरवे नमः एक एव परो बन्धुर्विषमे समुपस्थिते गुरुः सकलधर्मात्मा तस्मै श्रीगुरवे नमः भवारण्यप्रविष्टस्य दिग्मोहभ्रान्तचेतसा येन सन्दर्शितः पन्थः तस्मै श्रीगुरवे नमः तापत्रयाग्नितप्तानाम् अशान्तप्राणिनां भुवि गुरुरेव परा गङ्गा तस्मै श्रीगुरवे नमः सप्तसागरपर्यन्तं तीर्थस्नानफलं तु यत् गुरुपादपयोबिन्दोः सहस्रांशेन तत्फलम् शिवेरुष्टे गुरुस्त्राता गुरोरुष्टे न कश्चन लब्ध्वा कुलगुरुं सम्यक् गुरुमेव समाश्रयेत् गुकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतं रूपं च यो दद्यात् स गुरुस्मृतः त्रिनेत्रः शिवः साक्षात् द्विबाहुश्च हरिस्मृतः यो चतुर्वदनो ब्रह्मा श्रीगुरुः कथितः प्रिये देवकिन्नरगन्धर्वः पितृयक्षास्तु तुम्बुरुः मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिम् तार्किकाश्छान्दसाश्चैव देवज्ञाः कर्मठा प्रिये लौकिकास्ते न जानन्ति
गुरुतत्त्वं निराकुलम् महाहङ्कारगर्वेण तपोविद्याबलेन च भ्रमन्ते तस्मिन् संसारे घटीयन्त्रं तथा पुनः यज्ञिनोऽपि न मुक्ता स्युः न मुक्ताः योगिनस्तथा तापसा अपि नो मुक्ता गुरुतत्त्वात् पराङ्मुखा न मुक्तास्तु गन्धर्वाः पितृयक्षास्तु चराणाः ऋषयः सिद्धदेवाद्याः गुरुसेवा परान्मुखाः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि गुरुपदिष्टमार्गेण मनः शुद्धिं तु कारयेतु अनित्यं खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरम् किमत्र बहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभा चित्तविश्रान्ति विना गुरुकृपां पराम् खड्गपातेन छित्त्वा पाशाष्टकं शिशो सम्यगानन्दजनकः सद्गुरुसोऽभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकान् घोरान् यावच्चन्द्रदिवाकरो यावत्कल्पान्तको देहस्तावत् देवी गुरुं स्मरेत् गुरुलोको न कर्तव्यः स्वच्छन्दो यदि वा भवेत् ओङ्कारेण न वक्तव्यं प्राज्ञशिष्यै कदाचन गुरोरग्रेण वक्तव्यं सत्यं तु कदाचन गुरुं त्वं कृत्य हुं कृत्य गुरुसान्निध्यभाषण अरण्ये निर्जले देशे सम्भवेत् ब्रह्मराक्षस अद्वैतं भावये नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यादद्वैतं गुरुसन्निधौ दृश्यविस्मृतिपर्यन्तं कुर्याद् गुरुपदार्चनं तादृशस्यैव कैवल्यं न च तद्व्यतिरेकिण अपि सम्पूर्णतत्त्वज्ञो गुरुत्यागी भवेद्यदा भवत्येव हि तस्यान्तकाले विक्षेपमुत्कटम् गुरुः सती स्वयं देवी परेषां तु कदाचन उपदेशं न वै कुर्यात् तदा चेद्राक्षसो भवेत् आश्रमी कुर्यात् दुष्पानं परिसर्पणं दीक्षाव्याख्या प्रभुत्वादि गुरोराज्ञां न कारयेत् नोपाश्रमं च पर्यङ्कं न च पादप्रसारणं नाङ्गभोगादिकं कुर्यान्न लीलामपरामपि
सद्वापि यदुक्तं तन्न लङ्घयेत् कुर्वन्नाज्ञां दिवा रात्रो दासवन्निवसेत् गुरो अदत्तं न गुरोर्द्रव्य उपभुञ्जीत कर्हिचित् दत्तं च रङ्कवदग्राह्यं प्राणोऽप्येतेन लभ्यते पादुकासनशय्यादि गुरुणा यदभीष्टितं नमस्कुर्वीत तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुच्छायां न लङ्घयेत् नूल्बणं धारये द्वेषं नालङ्कारांस्ततोल्बणान् गुरुनिन्दाकरं दृष्ट्वा भावयेदथ वासयेत् स्थानं वा तत्परित्याज्यं जिह्वाच्छेदाक्षमो यदि मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुसन्त्राति पार्वती विजानन्ति महावाक्यं गुरोश्चरणसेवया ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं भासयन् ब्रह्मभावं च दीपो दीपान्तरं यथा गुरुप्रसादत स्वात्मन्यात्मारां निरीक्षणात् समता मुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते स्फटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मनि चिदाकारमानन्दं सोऽहमित्युत अंगुष्ठमात्रं पुरुषं ध्यायेच्च चिन्मयं हृदि तत्र स्फुरति यो भावः शृणु तत् कथयामि ते अजोऽहममरोऽहं च ह्यन्नादिनिधनो ह्यहम् अविकारश्चिदानन्दो ह्यणीयान्महतो महान् अपूर्वं परं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दं व्ययम् अगोचरं तथागम्यं नामरूपविवर्जितं निःशब्दं तु विजानीयात् स्वभावात् ब्रह्म पार्वती यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषु शीतोष्णत्वस्वभावत्वं तथा ब्रह्मणि शाश्वतम् यथा निजस्वभावेन कुण्डलकटकादय सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म शाश्वतम् स्वयं तथाविधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानात् यथा भवति तादृशम् गुरोर्ध्यानेनैव नित्यं देहि ब्रह्ममयो भवेत् स्थितश्च यत्र कुत्रापि मुक्तोऽसौ नात्र संशयः
ज्ञानं वैराग्यमैश्वर्यं यशस्वी समुदारतं षड्गुणैश्वर्ययुक्तो हि भगवान् श्रीगुरुप्रिये गुरुः शिवो गुरुर्देवो गुरुर्बन्धु शरीरिणां गुरुरात्मा गुरुर्जीवो गुरोर्न्यन्न विद्यते एकाकी निःस्पृहः शान्तः चिन्तासूयादिवर्जितः बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके गुरो प्रसादादन्यत्र सुखं नास्ति महीतले चार्वाकवैष्णवमते सुखं प्राभाकरे नहि गुरोपादान्तिके यद्वत् सुखं वेदान्तसम्मतम् न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वीतरागस्य मुनेरेकान्तवासिनः नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनि इन्द्रं च मन्यते रङ्कं नृपाणां तत्र का कथा यतः परं कैवल्यं गुरुमार्गेण वै भवेत् गुरो भक्तिरतिः कार्या सर्वदा मोक्षकाङ्क्षिभिः एक एवाद्वितीयोऽहं गुरुवाक्येन निश्चितः एवमभ्यस्तता नित्यं न सेव्यं वै वनान्तरम् अभ्यासान्निमिषेणैव समाधिमधिगच्छति आजन्मजनितं पापं तत्क्षणादेव नश्यति गुरुर्विष्णु सत्त्वमयो राजसश्चतुरानन तामसो रुद्ररूपेण सृजत्यवतिहन्ति च तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निःस्पृहः शान्तः स्थातव्यं तत्प्रसादतः सर्वज्ञपदमेत्याहुर्देहि सर्वमयो भुवि सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि सदेशः पुण्यभाजनः मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया यद्यप्यधीता निगमः षडङ्गा आगमा प्रिये अध्यात्मादीनि शास्त्राणि ज्ञानं नास्ति गुरुं विना शिवपूजारतो वापि विष्णुपूजारतोऽथवा गुरुतत्त्वविहीनश्चेत्तत् सर्वं व्यर्थमेव हि सर्वं स्यात् सफलं कर्म गुरुदीक्षा प्रभावतः गुरुलाभात् सर्वलाभो गुरुहीनस्तु बालिश तस्मात् सर्वप्रयत्नेन सर्वसङ्गविवर्जितः विहाय शास्त्रजालानि गुरुमेव समाश्रयेत् ज्ञानहीनो गुरु
त्याज्यो मिथ्यावादी विडम्बक स्वविश्रान्तिं न जानाति परशान्ति करोति किम् शिलायाः किं परं ज्ञानं शिलासङ्घप्रतारिणी स्वयं कर्तुं न जानाति परं निस्तारयेत् कथम् न वन्दनीयास्ते कष्टं दर्शनाद् भ्रान्तिकारका वर्जयेत्तं गुरुं दूरे धीरानेव समाश्रयेत् पाखण्डिनः पापरता नास्तिका वेदबुद्धयः स्त्रीलम्पटा दुराचाराः कृतघ्ना बकवृत्तयः कर्मभ्रष्टा क्षमानष्टा निन्द्यतर्कैश्च वादिनः कामिनः क्रोधिनश्चैव हिंस्राश्चण्डाः शठास्तथा ज्ञानलुप्तान् कर्तव्या महापापास्तथा प्रिये तेभ्यो भिन्नो गुरुः सेव्य एकभक्त्या विचार्य च सत्यं सत्यं पुनः सत्यं धर्मसारं मयोदितं गुरुगीता समं स्तोत्रं नास्ति तत्त्वं गुरोः परम् अनेन यत् भवेत् कार्यं तत् वदामि तव प्रिये लोकोपकारकं देवी लौकिं कतु विवर्जये लौकिकाधर्म तो याति ज्ञानहीनो भवानवे ज्ञानभावे च यत् सर्वं कर्म निष्कर्म शाम्यति इमां तु भक्तिभावेन पठेद्वै शृणुयादपि लिखित्वा यत् प्रसादेन तत्सर्वं फलमश्नुते गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतैर्दुःखैः सर्वदा प्रजपेन्मुदा गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधा मन्त्राः कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहन्त्री च सर्वसङ्कटनाशिनी यक्षराक्षसभूतादि चोरव्याघ्रविघातिनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणी यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरा सर्वविभूते सिद्धिदा भवेत् अथवा मोहने वश्ये स्वयमेव जपेत् सदा मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवराज्ञं प्रियकरं राजानं वशमानयेत् मुखस्तम्भकरं चैव गुणानां च विवर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्मसिद्धिदम् असिद्धं साधयेत् कार्यं न
नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम् मोहशान्तिकरं चैव बन्धमोक्षकरं परं स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवे यं यं चिन्तयते कां तं तं प्राप्नोति निश्चयं नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहम् शान्तिकरं नित्यं तथा वन्द्यासुपुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धनं निष्कामजापि विधवा पठेन् मोक्षं वाप्नुयात् सकामातु लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेत्तापहारकम् सर्वपापप्रशमनं धर्मकामार्थमोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् लिखित्वा पूजयेद्यस्तु मोक्षश्रियमवाप्नुयात् गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ता सौराश्च गणपत्याश्च वैष्णवा शैवः पाशुपतः सर्वे सत्यं सत्यं न संशयः जपं हीनासनं कुर्वनं हीनकर्मा फलप्रदं गुरुगीतां प्रयाणे वा सङ्ग्रामे रिपुसङ्कटे जपन् जयमवाप्नोति मरणे मुक्तिदायिका सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रेण संशयः गुरुमन्त्रो मुखे यस्य तस्य सिद्ध्यन्ति नान्यथा दीक्षया सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके भवमूलविनाशाय चाष्टपाशनिवृत्तये गुरुगीताम्भसि स्नानं तत्त्वज्ञ कुरुते सदा सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रपीठे चरन्ति च आसनस्था शयाना वा गच्छन्तस्तिष्ठन्तोऽपि वा अश्वारूढा गजारूढा सुषुप्ता जाग्रतोऽपि वा शुचिभूता ज्ञानवन्तो गुरुगीतां जपन्ति ये तेषां दर्शनसंस्पर्शात् पुनर्जन्म न विद्यते कुशदुर्वासने देवी ह्यासने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानस शुक्लं सर्वत्र वै प्रोक्तं वश्ये रक्तासनं प्रिये पद्मासने जपे नित्यं शान्तिवश्यकरं परम् वस्त्रासने च
दारिद्र्यं पाषाणिरोगसम्भवः मेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलम् कृष्णार्जुने ज्ञानसिद्धि मोक्षश्रीव्याघ्रचर्मणि कुशासने ज्ञानसिद्धि सर्वसिद्धिस्तु कम्बले आग्नेयं कर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च शान्तिजाप्ये वश्ये पूर्वमुखस्तथा याम्ये तु मारणं प्रोक्तं पश्चिमे च धनागमः अथ काम्यजपस्थानं कथयामि वरानने सागरान्ते सरित्तीरे तीर्थे हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटस्य धात्र्या मूले वा मठे वृन्दावने तथा पवित्रे निर्मले देशे नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतत् समारभेत् जाप्येन जयमाप्नोति जपसिद्धिं फलं तथा हीनकर्म त्यजेत् सर्वं गर्हितस्थानमेव च श्मशाने बिल्ममूले वा वटमूलान्तिके तथा सिद्ध्यन्ति कानके मूले चूतवृक्षस्य सन्निधौ आकल्पजन्मकोटीनां यज्ञ व्रततपः क्रियाः ताः सर्वाः सफला देवी गुरुसन्तोषमात्रतः मन्दभाग्याः यशक्ताश्च ये जनानानुमुन्वते गुरुसेवासु विमुखा पच्यन्ते नरकेषु च विद्याधनं बलं चैव तेषां भाग्यं निरर्थकं येषां गुरुकृपा नास्ति अधो गच्छन्ति पार्वती धन्या माता पिता धन्यो गोत्रं धन्यं कुलोद्भवः धन्या च वसुधा देवी यत्र स्यात् गुरुभक्तता शरीरमिन्द्रियं प्राणश्चार्थ स्वजनबन्धुताम् मातृकुलं पितृकुलं गुरुरेव न संशयः गुरुर्देवो गुरुर्धर्मो गुरोर्निष्ठा परं तप गुरो परतरं नास्ति द्विवारं कथयामि ते समुद्रे वै यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाशं तथात्मा परमात्मनि तथैव ज्ञानवान् जीवः परमात्मनि सर्वदा ऐक्येन रमते ज्ञानी यत्र कुत्र दिवानिशम् गुरुसन्तोषणादेव मुक्तो भवतु पार्वती अणिमादिषु भोक्तृत्वं कृपया देवि जायते
साम्येन रमते ज्ञानी दिवा वा यदि वा निशि एवं विधो महामौनि त्रैलोक्यसमतां व्रजेत् गुरुभावः परं तीर्थमन्यतीर्थं निरर्थकं सर्वतीर्थमयं देवी श्रीगुरोश्चरणाम्बुजम् कन्या भोगरता मन्दा स्वकान्तायाः परान्मुखा अतः परं मया देवी कथितन्न मम प्रिये अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरुवो बहवः सन्ति शिष्यवृत्तापहारका तमेकं दुर्लभं मन्ये शिष्यवृत्तापहारकम् चातुर्यवान् विवेकी च अध्यात्मज्ञानवान् शुचि मानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरुवो निर्मलाः शान्ता साधवो मितभाषिणः कामक्रोधविनिर्मुक्ताः सदाचारा जितेन्द्रियाः सूचकादिप्रभेदेन गुरवो बहुधा स्मृता स्वयं सम्यक् परीक्ष्याथ तत्त्वनिष्ठं भजेत् सुधी वर्णजालमिदं तद्वद् बाह्यशास्त्रं तु लौकिकं यस्मिन् देवि समभ्यस्तं स गुरुसूचकस्मृतः वर्णाश्रमोचितां विद्यां धर्माधर्मविधायिनीं प्रवक्तारं गुरुं विद्धि वाचकस्त्विति पार्वती पञ्चाक्षर्यादिमन्त्राणामुपदेष्टा तु पार्वती स गुरोर्बोधको भूयाद् भूयोरयमुत्तमः मोहमारणवश्यादितुच्छमन्त्रोपदर्शिनं निषिद्धगुरुरित्याहुः पण्डितास्तत्त्वदर्शिनः अनित्यमिति निर्दिश्य संसारे सङ्कटालयं वैराग्यपथदर्शिय स गुरुर्विहितः प्रिये तत्त्वमस्यादिवाक्यानामुपदेष्टा तु पार्वती कारणाख्यो गुरु प्रोक्तो भवरोगनिवारकः सर्वसन्देहसन्दोह निर्मूलनविचक्षण जन्ममृत्युभयज्ञो यः स गुरु परमो मतः बहुजन्मकृतात् पुण्याल्लभ्यते सौ महागुरु लब्ध्वा न पुनर्याति शिष्यः संसारबन्धनम् एवं बहुविधा लोके गुरवः सन्ति पार्वती तेषु सर्वः प्रयत्नेन सेव्यो हि परमो गुरुः स्वयं मूढा मृत्युभीता सुकृताः द्विरतिं गताः दैवान्निषिद्धगुरुगा यदि तेषां तु का गतिः
निषिद्ध गुरुशिष्यस्तु दुष्टसङ्कल्पदूषित ब्रह्मप्रलयपर्यन्तं न पुनर्याति मर्त्यताम् शृणु तत्त्वमिदं देवि यदा स्याद्विरतो नरः तदा सावधिकारीति प्रोच्यते श्रुतमस्तकैः अखण्डैकारसंब्रह्म नित्यमुक्तं निरामयं स्वस्मिन् सन्दर्शितं येन स भवेदस्य देशिकः जलानां सागरो राजा यथा भवति पार्वती गुरूणां तत्र सर्वेषां राजायं परमो गुरु मोहादिरहितः शान्तो नित्यतृप्तो निराश्रय तृणीकृतब्रह्म विष्णु वैभव परमो गुरु सर्वकालविदेशेषु स्वतन्त्रो निश्चलसुखी अखण्डैकारसास्वादतृप्तो हि परमो गुरु द्वैताद्वैतविनिर्मुक्तः स्वानुभूतिप्रकाशवान् अज्ञानान्ततमश्चेत्ता सर्वज्ञः परमो गुरु यस्य दर्शनमात्रेण मनसः स्यात् प्रसन्नता स्वयं भूयात् धृतिः शान्तिः स भवेत् परमो गुरु स्वशरीरं शवं पश्यन् तथा स्वात्मानमद्वयं यः स्त्रीकनकः मोहघ्नः स भवेत् परमो गुरु मौनी वाग्मीति तत्त्वज्ञो द्विधा भुच्छृणु पार्वती न कश्चिन्मौनिना लाभो लोकेऽस्मिन् भवति प्रिये वाग्मीतुत्कटसंसार सागरोत्तारणक्षमा यतोऽसौ संशयच्छेत्ता शास्त्रयुक्त्यनुभूतिभिः गुरुनाम जपादेवी बहुजन्मार्जितान्यपि पापानि विलयं यान्ति नास्ति सन्देहमण्वपि कुलं धनं बलं शास्त्रं बान्धवाः इमे मरणेनोपयुज्यन्ते गुरुरेको हि तारकः कुलमेव पवित्रं स्यात् सत्यं स्वगुरुसेवया तृप्ताः स्युः सकला देवा ब्रह्माद्या गुरुतर्पणात् स्वरूपज्ञानशून्येन कृतमप्यकृतं भवेत् तपोजपादिकं देवी सकलं बालजल्पवत् न जानन्ति परं तत्त्वं गुरुदीक्षापरान्मुखा भ्रान्ताः पशुसमाह्येते स्वपरिज्ञानवर्जितः तस्मात् कैवल्यसिद्ध्यर्थं गुरुमेव भजेत् प्रिये गुरुं विना न जानन्ति मूढास्तत्परमं पदम् भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशया क्षीयन्ते सर्वकर्माणि गुरोः करुणया शिवे कृताया गुरुभक्त
यस्तु वेदशास्त्रानुसारत मुच्यते पातकाद्घोरात् गुरुभक्तो विशेषतः। दुस्सङ्गं च परित्यज्य पापकर्म परित्यजेत् चित्तचिह्नमिदं यस्य तस्य दीक्षा विधीयते। चित्तत्यागः नियुक्तश्च क्रोधगर्वविवर्जितः द्वैतभावपरित्यागी तस्य दीक्षा विधीयते। एतल्लक्षणसंयुक्तं सर्वभूतहिते रतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते। अत्यन्तचित्तपक्वस्य श्रद्धाभक्तियुतस्य च प्रवक्तव्यमिदं देवी ममात्मप्रीतये सदा। सत्कर्म परिपाकाच्च चित्तशुद्धस्य धीमतः साधकस्यैव वक्तव्या गुरुगीता प्रयत्नतः। नास्तिकाय कृतघ्नाय दाम्भिकाय शठाय च अभक्ताय विभक्ताय न वाच्येयं कदाचन। स्त्रीलोलुपाय मूर्खाय कामोपहत चेतसे निन्दकाय न वक्तव्या गुरुगीता स्वभावतः। एकाक्षरप्रदातारं यो गुरुर्नैव मन्यते श्वानयोनिषदं गत्वा चाण्डालेष्वपि जायते। गुरुत्यागात् भवेन् मृत्युर्मन्त्रत्यागात् दरिद्रता गुरुमन्त्रपरित्यागी रौरवं नरकं व्रजेत्। शिवक्रोधात् गुरुस्त्राता गुरुक्रोधात् शिवो नहि तस्मात् सर्वप्रयत्नेन गुरोराज्ञां न लङ्घयेत्। सप्तकोटिमहामन्त्राश्चित्तविभ्रंशकारका एक एव महामन्त्रो गुरुरित्यक्षरद्वयम्। न मृषा स्यादियं देवी मत्तृप्तिः सत्यरूपिणी गुरुगीता समं स्तोत्रं नास्ति नास्ति महीतले। गुरुगीतामिमां देवी भवदुःखविनाशिनीं गुरुदीक्षा विहीनस्य पुरतो न पठेत् क्वचित्। रहस्यमत्यन्तरहमेतन्न पापिना लभ्यमिदं महेश्वरी अनेकजन्मार्जितपुण्यपाकात् गुरोस्तु तत्त्वं लभते मनुष्यः। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरोपादोदकं पीत्वा शेषं शिरसि धारयन्। गुरुपादोदकं पानं गुरुरुच्छिष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरुर्नाम्नः सदा जपः। गुरुरेको जगत्सर्वं ब्रह्म विष्णु शिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुम्। ज्ञानं विना
पदं लभ्यते गुरुभक्तितः गुरुसमानतो नान्यत् साधनं गुरुमार्गिणाम् गुरुः कृपाप्रसादेन ब्रह्मविष्णुशिवादयः सामर्थ्यं भजनः सर्वे सृष्टिस्थित्यन्तकर्मणि मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयं स्मृतिवेदपुराणानं सारमेव न संशयः यस्य प्रसादादहमेव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मरूपं तस्यां घ्रिपदं प्रणतोऽस्मि नित्यम् अज्ञानतिमिरान्धस्य विषयाक्रान्तचेतसः ज्ञानप्रभाप्रदानेन प्रसादं कुरु मे प्रभो।